नमस्कारः श्रोतारः, भवतां हार्दिकम् अभिनन्दनमस्ति इह संस्कृत साप्ताहिकी कार्यक्रमे। अहमस्मि लता, कार्यक्रमस्य प्रवाचिका। आयान्तु ऋग्वेदे उक्तेन मन्त्रेण समं कार्यक्रमं समारभामहे। ओम अतितृष्टं ववक्षिथाथैव सुमना असि प्राप्राण्ये यन्ति पर्यन्य आसते येषां सख्ये असि श्रितः। अर्थात विद्यार्थं पिपासुभ्यः जलरूपिणीं विद्याज्ञानं प्रदाय ये जनाः तृप्तं कुर्वन्ति, मोदं च प्रापयन्ति, ते एव जगति पूजनीयाः भवन्ति अथ सम्मानं प्राप्नुवन्ति। एतादृक् एव मूल्यज्ञान समन्वितम् अस्ति अस्मदीयं संस्कृतं वाङ्मयम्, यस्य प्रतीकमात्रं भवन्तः एतस्मिन् कार्यक्रमे क्रमेण अनुभविष्यन्ति। किमधिकं तावत् सर्वादौ सुभाषितं प्रस्तौमः। सुभाषितं गायति डॉक्टर रूपलाल शर्मा। कलहान्तानि हर्म्याणि कुवाक्यानां च सौहृदम् कुराजान्तानि राष्ट्राणि कुकर्मान्तं यशो नृणाम्। अर्थात झगड़ों से परिवार टूट जाते हैं, गलत शब्द के प्रयोग करने से दोस्ती नष्ट हो जाती है, बुरे शासकों के कारण राष्ट्र का विनाश होता है तथा बुरे कर्म करने से यश भी नष्ट हो जाता है। श्रोतृवृन्दाः, प्रसंगपरकीया अस्ति कार्यक्रमस्य अग्रिमा श्रृंखला। शृण्वन्तु तावत् नरेन्द्र दत्त सेमवाल स्वरान्वितं सुमधुरं प्रसंगप्रभागम्। नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय। नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय। नमः शिवाय, नमः शिवाय, नमः शिवाय, ओम नमः शिवाय, नमः शिवाय, नमः शिवाय, नमः शिवाय, ओम नमः शिवाय। संचरणशीलाः श्रीमन्तः श्रोतृजनाः, इदानीम् आसप्ताहं प्रवर्तमानाः घटनाः एतस्मिन् साप्ताहिक वार्ताभागे प्रस्तोष्यन्ते। तावत् जगतः घटनाक्रमाः संकलय्य भवतां समक्षं प्रस्तौति डॉक्टर सुषमा कुमारी। गुजरात विधानसभीय निर्वाचनेषु भारतीय जनता पार्टीति दलस्य भद्रतम प्रदर्शनं विधाय विजयमधिगतम्। अपरत्र हिमाचल प्रदेशे च कांग्रेस दलं स्पष्टं बहुमतम् अधिगतमस्ति। प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रतिपादितं यत् गुजरात हिमाचल प्रदेशे च विधानसभा निर्वाचनेषु भारतीय जनता पार्टी इति दलस्य जनादेशः नूतन भारतस्य आकांक्षाः प्रदर्शयति। उत्तर प्रदेशे मैनपुरी आसनात् समाजवादी पार्टी इति दलस्य पदप्रत्याशी डिम्पल यादवेन विजयम् अधिगतमस्ति। बीसीसीआई इति भारतीय क्रिकेट नियन्त्रण मण्डलेन श्रीलंका, न्यूजीलैंड, ऑस्ट्रेलिया देशैः साकं सीमित कालांशस्य श्रृंखलायाः घोषणा विहितास्ति। प्रवर्तमान वर्षाय वन्य जीव संरक्षण संशोधन विधेयकः संसदि अनुमोदितः। उड़ान इति योजनान्तर्गतं देशे साम्प्रतं यावत् 2 लक्षाधिकाः यात्रिणः वैमानिक सेवाभिः लाभान्विताः जाताः। स्वाध्यायशीलाः शुभचिन्तकाः, कार्यक्रमस्य अग्रिमः ज्ञानविज्ञानाख्यः प्रभागः सदैव अस्मान् गुरुज्ञानैः तृप्तं करोति। अत्र संस्कृत जगतः प्रसिद्धैः गुरुभिः सह
साक्षात्कारः समाचर्यते। अद्यतने कार्यक्रमे अस्माभिः सह संवादार्थम् अतिथित्वेन समुपस्थितः अस्ति डॉ यज्ञदत्त शर्मा। भवता समं संवादं साधयति सुरेश चंद्र शर्मा। ज्योतिषामयनं चक्षुः निरुक्तं श्रोत्रमुच्यते। पाणिनीय शिक्षायां प्रतिपादितः वेदांग प्रमुखः एषः ज्योतिषशास्त्र विषयः अद्य अस्माकं संवाद प्रभागस्य मुख्याधारः। मित्राणि, एतस्मिन् विषये संवादाय अद्य आकाशवाण्याम् अस्माभिः सह समुपस्थिताः सन्ति त्रिपुरा राज्यस्थस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य एकलव्य परिसरस्य ज्योतिष विद्या शाखायाः सहायकाचार्याः डॉ यज्ञदत्त शर्मा वर्याः। यज्ञदत्त वर्याणां वयम् आकाशवाणी पक्षतः हार्दिकम् अभिनन्दनं स्वागतं च कुर्मः। नमः शंकर शारदाभ्यां श्री गुरुभ्यो नमः। सर्वेभ्यः सादरं प्रणामाः। आकाशवाण्यां ये कर्मयोगिनः सन्ति तेषां समेषां हार्दिकम् अभिनन्दनम्। ये महता परिश्रमेण संस्कृत समाचारान् विचारान् च आकाशवाणी माध्यमेन प्रसारयन्ति कार्यक्रमस्यास्य पृच्छकानां डॉक्टर सुरेशवर्याणामपि अभिनन्दनं करोमि। यज्ञदत्त महाभागाः, सर्वप्रथमं वयं प्रष्टुमिच्छामः यत् एतस्मिन् वैज्ञानिकयुगे ज्योतिषशास्त्रस्य महत्त्वं किम्, अपि च अनेन कथं जनाः आत्मकल्याणं कर्तुं शक्नुवन्ति इति। भवताम् अयं प्रश्नः अतीव प्रासङ्गिकः। अस्मिन् वर्तमान वैज्ञानिक युगेऽपि ज्योतिषशास्त्रस्य व्यर्थता नास्ति। यतोहि ज्योतिषशास्त्रमपि विज्ञानमेव अस्ति। सिद्धान्त ज्योतिषे अंकगणितं, बीजगणितं, ग्रहगणितं, गोलगणितादिकं प्रतिपाद्यते। एते सर्वेऽपि विषयाः वैज्ञानिकाः एव। अतएव भास्कराचार्यः त्रुट्यादि प्रलयान्तकालकलना इत्यादिना सिद्धान्त ज्योतिषस्य लक्षणं कृतवान्। यदा पाश्चात्याः गणनाम् अपि न जानन्ति स्म तदा अस्माकं ऋषिभिः आधुनिकयन्त्रं विना योगबलेन न केवलं ग्रहाणां संख्या विषये अपि तु तेषां गति, स्थिति, कक्षाक्रम, चन्द्रग्रहण, सूर्यग्रहणादि वैज्ञानिक विषयाणां प्रतिपादनं कृतवन्तः, यत् इदानीमपि जनानां कौतुकं जनयति। एवं विधस्य सिद्धान्त ज्योतिषस्य प्रवृत्तिः फलज्योतिषस्य कृतेव विद्यते। फलज्योतिषमपि विज्ञानमेव वर्तते। यदि सिद्धान्त ज्योतिषं बीज रूपमस्ति तदा फलित ज्योतिषमपि फलरूपमस्ति। सिद्धान्त ज्योतिषं विना फलित ज्योतिषस्य सार्थकता न विद्यते। सिद्धान्त ज्योतिष माध्यमेन गणितादिबलेन अस्माभिः कस्यापि जातकस्य जन्म विवरणादि माध्यमेन कुण्डली निर्माणं क्रियते। तदनन्तरं फलादेशादिकम् अस्माभिः उच्यते। तत्र यदि जन्म नक्षत्रम् अश्विनी नक्षत्रम् इति यदि उच्यते तदा अस्य कोऽर्थः इति चेत् जन्म समये चन्द्रः आकाशे अश्विनी नक्षत्रे आसीत्। एवमेव पञ्चाङ्गेषु अपि पश्यन्तु, तत्र तिथिः, नक्षत्र, वार इत्यादि विषयाः प्रतिपाद्यन्ते। तत्र तिथिः नाम चन्द्रस्य दिनम्, अर्थात् सूर्यचन्द्रमसोः 12 अंश तुल्यान्तरं तत्र भवति। अपि च सिद्धान्त ज्योतिषे समय विषये अपि अत्यन्त सूक्ष्मरीत्या प्रतिपादनं कृतं वर्तते। तत्र त्रुट्यादि इत्यत्र त्रुटि शब्दस्य कः अर्थः इति चेत् वर्तमान सेकेंड इत्यस्य अत्यन्तं सूक्ष्म भागः, अर्थात वर्तमान यत् सेकेंड विद्यते तदापेक्षया 40,000,032 लक्ष तुल्य भागेभ्यः सूक्ष्मतमा वर्तते त्रुटि। तादृशस्य सूक्ष्मातिसूक्ष्मकालस्य अत्र विवेचना कृता वर्तते। अतः नितान्तं वैज्ञानिकं विषयम्। अपि च फलिज्योतिषं यद् मनुष्याणां पूर्वार्जित शुभाशुभादिफलान् प्रतिपादयति, तेन कदा रोगः भविष्यति, कदा धनादि पदादि शुभ फलं प्राप्स्यते इत्यादि ज्ञानमपि ज्योतिषमाध्यमेन कर्तुं शक्यते। यदि रोगादिकं भवति चेत् तस्य पूर्वज्ञानं कृत्वा
जपहोम चिकित्सादिभिः तस्य शमनं कर्तुं शक्यते। अपि च वास्तुशास्त्रविषयेऽपि तत्र भूरिशः विचाराः विद्यन्ते। कथं वास्तुशास्त्रदृष्ट्या गृहनिर्माणं क्रियते चेत् साधारणे लघुगृहे अपि राजप्रासादमिव सुखं प्राप्तुं शक्यते। यदि वास्तुशास्त्रं विना अस्माभिः राजप्रासादमपि निर्मीयते तदा तत्रापि सुखं न लभ्यते। महाभागाः सम्प्रति प्रश्नः यत् ज्योतिषिकानां विषये क्वचित् समाजे या हेयभावना वर्तते तत्र कारणं किम्, अपि च किं निवारणं भवितुम् अर्हति? भवताम् अयमपि प्रश्नः अतीव प्रासङ्गिकः विद्यते। यदा अन्यैः मार्गैः जनानां दुःखस्य शमनं न भवति तदा आस्थान्वितजनाः अतितमां श्रद्धामावहन्तः ज्योतिषिकम् उपसर्पन्ति। सामान्यजनानां कृते ते सर्वेपि ज्योतिषकाः भवन्ति ये यत्र तत्र उपविष्टाः नगरग्रामेषु भ्रमन्तः वा फलप्रवचनपरा भवन्ति अथवा कुहुकविद्यायां निपुणाः, केचन करणपिशाचनियादिविद्यासु कुशलाः अथवा कस्यचित् शरीरे कस्यचित् देवस्य आदेशमाध्यमेन केचन फलादेशं कुर्वन्ति। परञ्च न एते ज्योतिषिकाः अपि तेषां फलादेशः न मन्तव्य इति वराहमिहिराचार्याणां मतं विद्यते। कुहुकादेशपिहितैः करणोपश्रुतिहेतुभिः कृतादेशो न मन्तव्य न सदैववित् इति। अनेन जनानां दुःखशमनं न भवति अपितु इतोऽपि वर्धते। अपि च केचन अशास्त्रीय कुयोगान् प्रचारयन्ति, जनेषु भयमुत्पादयन्ति। यथा कालसर्प नामकः एकः कुयोगः प्रसिद्धतमः जगति विद्यते। वस्तुतः अस्य योगस्य कुत्रापि शास्त्रे प्रमाणं न लभ्यते। समाजे ज्योतिषविद्यायाः सरलरूपेण प्रचारः प्रसारः अथवा जागरूकता अभियानशिबिरमाध्यमेनापि जनानां तत्र एतादृश्यः समस्याः अथवा भ्रान्त्यः दूरीकर्तुं शक्यन्ते। संवाद प्रभागस्य अन्तिमे चरणे भवतां सन्देशः कः? केन प्रकारेण ज्योतिषशास्त्र अध्येतारः जीवने समाजे च आदर्शमयाः भवितुं शक्नुवन्ति? श्रोतृवर्येषु ये ज्योतिषशास्त्र अध्येतारः सन्ति तेषु मम निवेदनं यत् यथा समये यथाविधि उपनयनादि वैदिक संस्कारान् कृत्वा व्याकरणं पठेत्। ततः परम् अङ्कगणितं बीजगणितं पठित्वा सिद्धान्त ज्योतिषं पठेत्। ततः होराशास्त्रं संहिताशास्त्रम् अपि पठित्वा सदाचारपरः मन्त्रानुष्ठान तत्परो भवेत्। उक्तमपि होरापार समुद्र पारगमने नूनं समर्थो महान् पाट्याख्ये गणिते च बीजगणिते यो दर्भगर्भाग्रधीः सिद्धान्ते स्फुटवासना प्रकथने भेदैरनेकैर्युते गोले स्यात् कुशलः स एव गणको योग्यः फलादेशके। वस्तुतः धर्मेण हन्यते ग्रहाः इति उक्तिवशात् यः स्वधर्मरतो भवति तस्य ग्रहैः संसूच्यमानम् अशुभफलं स्वतः नश्यतीति। यज्ञदत्त महोदयाः पौनः पुण्येन भवद्भ्यः हार्दिकं धन्यवादं ज्ञापयामि। सादरं प्रणामाः। नमो नमः। कार्यक्रमेऽस्मिन् उपस्थितेभ्यः श्रोतृवर्येभ्यः मदीयाः हार्दाः धन्यवादाः, सादरं प्रणामाः। जयतु संस्कृतं, जयतु भारतम्। श्रोतृवृन्दाः कार्यक्रमस्य अग्रिमे श्रृंखलाक्रमे संस्कृत जगता समाचर्यमाणाः गतिविधयः प्रस्तोष्यन्ते। प्रस्तुतकर्ता अस्ति दिव्यानंद झाः। श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालये वेद वेदांग पीठान्तर्गतेन व्याकरण विभागेन समायोजिता दिवसत्रयव्यापिनी राष्ट्रिय संगोष्ठी। एषा संगोष्ठी दिसम्बर मासस्य 7 दिनांकतः आरभ्य 9 दिनांकपर्यन्तं प्रचलिता। तत्र प्रथम दिवसस्य विषयः आसीत् व्याकरण तन्त्रागमयोः शब्द विषयकावधारणाः। द्वितीय दिनस्य विषयः आसीत् महाभाष्य काव्यशास्त्रयोः प्रयुक्त न्यायाः। अन्ते तृतीय दिनस्य च विषयः आसीत् नागेश भट्टस्याभिनव सिद्धान्ताः। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य स्नातकोत्तर व्याकरण विभागेन अपि एका त्रिदिवसीया राष्ट्रिय कार्यशाला
कार्यशाला समायोजिता। कार्यशालायाः विषयः आसीत् लैंगिक संवेदनशीलता। एषा कार्यशाला दिसम्बर मासस्य 7 दिनाङ्कतः 9 दिनाङ्कपर्यन्तम् आयोजिता। रामकृष्ण मिशन विवेकानंद एजुकेशनल एंड रिसर्च इंस्टीट्यूट इति संस्थायाः संस्कृत दर्शन विभागाभ्याम् एका अन्ताराष्ट्रिय अन्तर्जालीय कार्यशाला आयोज्यते। अस्याः कार्यशालायाः विषयः अस्ति भूतिव्याख्यायुतः परिभाषेन्दुशेखरः। अस्य आयोजनम् आगामि वर्षे जनवरी मासस्य 5 दिनाङ्कतः फरवरी मासस्य 6 दिनाङ्कपर्यन्तम् भविष्यति। श्रोतारः अधुना बालवल्लरी भागे शिक्षाप्रदां कथां श्रोष्यन्ति भवन्तः। कथावाचिका अस्ति डॉक्टर साधना शर्मा। बालाः, इदानीम् अहं कथाम् एकां श्रावयामि। कथायाः शीर्षकः अस्ति के सन्ति विजेतारः। स्वर्गे स्वं स्वम् अधिकारं कर्तुं देवाः दानवाश्च संघर्षं कर्तुं प्रवृत्ताः। विष्णुः तान् पृथक् पृथक् तेषां हितम् अहितं च प्राबोधयत्। परन्तु यदा अनुकूलः परिणामः कश्चित् नैव निश्चितः तदा एतत् कृते प्रतिस्पर्धाम् एकाम् आयोजयितुं विष्णुः स्वाशयं प्रकाशितवान्। सः भोजनप्रतियोगिताम् आयोजयत्। तत्र देवान् दानवान् च भोजनाय निमन्त्रितवान्। कथितवान् च ये अत्र विजेष्यन्ते ते स्वर्गे अधिकारं करिष्यन्ति। भोजनं कर्तुं कश्चित् स्वकीयं कूर्परं तिरश्चीनं न कुर्यात्। इदम् असम्भवमासीत्। दानवाः पशुवत् यत्र भोजनं कृत्वा आत्मनः बुद्धेः मन्दतां प्रकाशितवन्तः तत्रैव देवाः परस्परं सम्मुखे उपविश्य स्वहस्तेन अन्यं भोजयन्तः अन्यहस्तेन च स्वयं भुञ्जानाः बुद्धेः कौशलं प्रदर्शितवन्तः। विष्णुः देवान् एव प्रतियोगितायां विजितान् अघोषयत्। ततः देवाः एव स्वर्गे अधिकारिणः सन्ति। अत एव बालाः उक्तं येषां पार्श्वे मतिः स्वीया तेन मुह्यन्ति संकटे स्वेष्टानि सर्वकार्याणि मत्यैव साधयन्ति ते। संस्कृताध्ययने लग्नाः धीमन्तः जनाः साम्प्रतम् एकं भारतं श्रेष्ठं भारतमित्याख्ये प्रभागे मुदिता वेतालः भाषात्रये 5 वाक्यानि शिक्षयिष्यति। प्रथमं वाक्यमस्ति संस्कृत व्याकरणस्य प्रथम ग्रंथः कः अस्ति। पहला वाक्य है संस्कृत व्याकरण का प्रथम ग्रंथ किसे माना गया है। मैथिली में संस्कृत व्याकरण केर पहिल ग्रंथ ककरा मानल गेल अछि। द्वितीयं वाक्यमस्ति संस्कृत व्याकरणस्य प्रथमः ग्रंथः अष्टाध्यायी अस्ति। दूसरा वाक्य है अष्टाध्यायी संस्कृत व्याकरण का प्रथम ग्रंथ है। मैथिली में अष्टाध्यायी संस्कृत व्याकरण केर पहिल ग्रंथ अछि। तृतीयं वाक्यमस्ति अष्टाध्यायी ग्रंथस्य रचनां कः कृतवान्। तीसरा वाक्य है अष्टाध्यायी की रचना किसने की। मैथिली में अष्टाध्यायी का रचना के कैलनी। चतुर्थं वाक्यमस्ति अष्टाध्यायी ग्रंथस्य रचनां महर्षिः पाणिनिः कृतवान्। चौथा वाक्य है अष्टाध्यायी की रचना पाणिनि ने की है। मैथिली में अष्टाध्यायी का रचना आचार्य पाणिनि कैलनी। पंचमं वाक्यमस्ति महर्षि पतंजलि कृतं महाभाष्यं संस्कृत व्याकरणस्य द्वितीयं ग्रंथमस्ति। पांचवा वाक्य है दूसरा संस्कृत व्याकरण का ग्रंथ पतंजलि कृत महाभाष्य है। मैथिली में संस्कृत व्याकरण केर दोसर ग्रंथ पतंजलि कृत महाभाष्य थे। धन्यवादाः। श्रोतृवृन्दाः आन्वीक्षिकी अंशं प्रस्तोष्यामः। अत्र गतसाप्ताहिक्यः इतिहासे घटिताः घटनाः प्रस्तोष्यन्ते। तावत् इह श्रूयन्ताम्। दिसम्बर मासस्य 5 दिनाङ्के भारतस्य महान् दार्शनिकः योगी गुरुः लेखकः अथ देशभक्तः श्री औरोबिन्दो वर्यः जन्म लब्धवान् आसीत्। दिसम्बर मासस्य 6 दिनाङ्के डॉ भीमराव अम्बेडकर वर्यस्य पुण्यतिथिः मान्यते। अस्यैव मासस्य 7 दिनाङ्के सशस्त्र सेना ध्वज दिवसः परिपाल्यते। दिसम्बर 8 तिथौ सम्पूर्णे विश्वे महात्मनः गौतम बुद्धस्य उपदेशानां सम्मानाय बोधि दिवसः मान्यते।
श्रोतृजनाः कार्यक्रमस्य अद्यतनः अङ्कः साम्प्रतम् अवसानं प्रति याति। कार्यक्रमस्य विषये स्वीय प्रतिक्रियाः अवश्यं प्रेषयन्तु इति निवेदयामि। साम्प्रतं नवाङ्केन समम् अग्रिमे सप्ताहे आगन्तुं भवन्तः अस्मान् आज्ञापयन्तु। तावत् नमो नमः।